ईएम आकाशवाणी। प्रति वार्ताः श्रूयन्ताम् प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्रमोदी महाराष्ट्रस्य छत्रपति शिवाजी महाराज टर्मिनस इत्यस्मात् स्थानात् द्वयोः वन्दे भारत रेलयानयोः उद्घाटनं विधाय प्रोक्तवान् यत् वन्दे भारतम् इति द्रुत रेलयानैः रेलयात्रायां क्रान्तिः आनीता, अपि च अस्य रेलयानस्य सौविध्यानाम् अनुभवं कर्तुं जनेषु रोमाञ्चः जनितः। प्रधानमन्त्री नरेन्द्रमोदी प्रोक्तवान् यत् विश्वस्य समृद्धि उज्ज्वल भविष्यः च भारतस्य समृद्धौ अन्तर्निहितौ स्तः। सहैव प्रधानमन्त्री लखनऊनगरे उत्तरप्रदेश वैश्विक निवेशक सम्मेलनम् अपि उद्घाटितवान्। इसरो इत्यन्तरिक्षानुसन्धान संघटनेन SSLV-D2 इत्यनेन उपग्रह प्रक्षेपणयानेन त्रयाणाम् उपग्रहाणां सफल प्रक्षेपणं कृतम्। अपि च तृतीया खेलो इंडिया विंटर गेम्स इति क्रीडास्पर्धा जम्मू कश्मीरयोः बारामुला जनपदस्य गुलमर्गे समारब्धा। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी अद्य प्रोक्तवान् यत् वन्दे भारतम् इति द्रुत रेलयानैः रेलयात्रायां क्रान्तिः आनीता, अपि च अस्य रेलयानस्य सौविध्यानाम् अनुभवं कर्तुं जनेषु रोमाञ्चः जनितः। तेन इदं वक्तव्यं महाराष्ट्रस्य छत्रपति शिवाजी महाराज टर्मिनस इत्यस्मात् स्थानात् द्वयोः वन्दे भारत रेलयानयोः उद्घाटन सत्रावसरे प्रदत्तम्। मुम्बई सोलापुरयोः मुम्बई शिरडी नगरयोः च मध्ये चालिताभ्यां वन्दे भारत रेलयानाभ्यां सह अधुना देशे 10 वन्दे भारत रेलयानानि प्रचलन्ति। अवधेयं यत् महाराष्ट्र एव प्रथम राज्यं वर्तते यत्र सर्वाधिकानि 4 वन्दे भारत रेलयानानि प्रचलन्ति। श्रीमोदी प्रोक्तवान् यत् देशे अधुना यावत् वन्दे भारतम् रेलयानैः 17 राज्येष् 80% जनपदाः परस्पर योजिताः वर्तन्ते। प्रधानमन्त्री नरेन्द्रमोदी अद्य प्रोक्तवान् यत् विश्वस्य समृद्धिः उज्ज्वल भविष्यः च भारतस्य समृद्धौ अन्तर्निहितौ स्तः। श्रीमोदी लखनऊनगरे अद्य उत्तरप्रदेश वैश्विक निवेशक सम्मेलनम् 23-23-शततमाब्दस्य उद्घाटनानन्तरं समारोहं सम्बोधयति स्म। श्रीमोदी प्रोक्तवान् यत् भारतम् एकेन विपणिरूपेण अधुना समेकितं भवति, अपि च प्राशासनिक प्रक्रियाः साधारणतया प्रवर्तन्ते। सः प्रोक्तवान् यत् वर्तमान सत्रस्य आयव्ययपत्रेण एतदेवं दर्शयते। सः इदमपि प्रोक्तवान् यत् अद्य भारते स्वास्थ्य शिक्षा हरित विकास सामाजिक आधारभूत संरचना समेत्य विभिन्न क्षेत्रेषु निवेशस्य बहवः अवसराः उपलभ्यन्ते। श्रीमोदी अवोचत् यत् भारतं किंकर्तव्य विमूढ भूत्वा नैव अपितु दृढनिश्चयेन संशोधन विकास कार्याणि च कुर्वदस्ति। देशस्य विकास्यमानायाः वैश्विकार्थिक वृद्ध्याः उल्लेखं कुर्वन् प्रधानमन्त्री प्रोक्तवान् यत् कोविड महामारीं रूस यूक्रेन संकटं च समेत्य विभिन्न वैश्विक संकटान् प्राप्य अपि भारतं विश्वे तीव्रगत्या वर्धमाना अर्थव्यवस्था अभवत्। प्रधानमन्त्री प्रोक्तवान् यत् नागरिकाणाम् अपेक्षास् स्पष्ट परिवर्तनं दृश्यते, अपि च ते अधुना भारतं विकसित राष्ट्ररूपेण द्रष्ट्मिच्छन्ति। अनया अपेक्षया सर्वकारः इतः अपि अधिकानि कार्याणि कर्तुं प्रेरितः क्रियते। प्रधानमन्त्री प्रोक्तवान् यत् अधुना उत्तरप्रदेशः सुशासन शान्ति न्याय व्यवस्था स्थिरतादि विषयेभ्य प्रसिद्धः अस्ति। त्रिदिवसात्मके अस्मिन् सम्मेलने नीति निर्धारकैः उद्योगपतिभिः विचारकैः विश्वस्य विभिन्न नेतृभिः च सम्मिल्य अवसरान् ज्ञातुं परस्परं योगदानं चाधिकृत्य कार्यं कृतम्। भारतीयान्तरिक्षानुसन्धान संघटनम् इत्यस्य प्रमुखः एस सोमनाथः प्रोक्तवान् यत् इदं संघटनम् PSLV इति ध्रुवीय उपग्रह प्रक्षेपयानस्य SSLV इति लघु उपग्रह प्रक्षेपयानस्य च अस्मिन् वर्षे प्रक्षेपणं करिष्यति। सः अद्य प्रातः अनन्तरं वार्ताहरैः सह संवादं करोति स्म। विगतवर्षे SSLV-D इत्यस्य प्रथम अभियानस्य प्रक्षेपणावधौ समुपगतां
प्रारम्भिक समस्याम् अधिकृत्य उल्लेखं कुर्वन् श्रीसोमनाथन् प्रोक्तवान् यत् इयम् एका साधारण समस्या आसीत् यस्याः अनन्तरं संशोधनात्मक कार्यं विहाय सर्वाः समस्याः समाधातुं समीक्षान्वेषणं कृतम्। इसरो प्रमुखः प्रोक्तवान् यत् अन्तरिक्ष संघटनम् अस्मिन् वर्षे नवीन केन्द्रे वाणिज्यकोपग्रह प्रक्षेपणस्य सज्जां करोति। सः इदमपि प्रोक्तवान् यत् इसरो संघटनं ब्रिटेनस्थे वन वेब इत्यस्य संघटनस्य 36 उपग्रहाणां प्रक्षेपणं विधास्यति। संस्कृतवार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर इति चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रपति द्रौपदी मुर्मुवर्या स्वस्थजीवनाय योगस्य उपादेयतां समर्थितवती। मुर्मुवर्या अद्य ओडिशायाः भुवनेश्वरनगरे ज्ञानप्रभा मिशनेति अभियानस्य स्थापना दिवस कार्यक्रमे सम्बोधयति स्म। सा प्रोक्तवती यत् अनेकैः देशैः जनानां जीवने योगस्य महत्वम् अनुभूतम्। इदं परिवर्तनं 14th-century एकविंशति दिनांके प्रतिवर्षम् एतं दिवसम् अन्ताराष्ट्रिय योग दिवस रूपेण स्वीकर्तुं संयुक्तराष्ट्रस्य निर्णयानन्तरम् अभवत्। मुर्मुवर्या प्रोक्तवती यत् योगः न केवलं शरीरायासजनन व्यायामः अस्ति अपितु योगशब्देन शरीर मन आत्मनां परस्पर सामञ्जस्यम् अभिधीयते। उत्तराखण्ड सर्वकारेण प्रतियोगी परीक्षासु पारदर्शिता निष्पक्षता च सुनिश्चेतुम् उत्तराखण्ड प्रतियोगी परीक्षा प्रवेशे अनुचित साधनानि विरुध्य अध्यादेशाय स्वीकृतिः प्रदत्ता। अध्यादेशस्योद्देश्यं राज्ये प्रवेश परीक्षासु अनुचित साधनानां उपयोगं विरुध्य एतानि साधनानि अपराधश्रेण्यां घोषितुम् अस्ति। कैरपि जनैः मुद्रणकेन्द्रैः सेवा प्रदातृ संघटनैः प्रबन्धन प्रणाल्या शिक्षण संस्थाने च प्रवेश परीक्षासु अनुचित साधनानां उपयोगे सुविधा प्रदाने च संलिप्ततायां सति तेषां विरुध्य अध्यादेशे कठोराणि प्रावधानानि कृतानि सन्ति। यदि आरोपाः सिध्यन्ते तर्हि अधिकतम आजीवन कारावासस्य 10 crore rupees दण्डशुल्कस्य च प्रावधानम् अस्ति। एनटीए इति राष्ट्रिय परीक्षा आयोगः केन्द्रीय विश्वविद्यालयेषु स्नातक पाठ्यक्रमेषु प्रवेशाय सीयूईटी यूजी 23-23 इति वर्षम् सम्मिलित प्रवेश परीक्षायाः आयोजनम् 21 मई दिनांकात् आयोजयिष्यति। परीक्षायै आवेदनपत्राणि अन्तर्जालमाध्यमेन ह्यः समारभ्य स्वीक्रियन्ते। आवेदनाय अन्तिमा तिथिः मार्चमासस्य 12th अस्ति। विश्वविद्यालय अनुदान आयोगस्य अध्यक्षः प्रोफेसर एम जगदेश कुमार एकस्मिन् ट्वीट सन्देशे प्रोक्तवान् यत् प्रत्याशिनां संख्यायाः विषय विकल्पानां च आधारे परीक्षा विविध दिवसानां त्रिषु सत्रेषु आयोजयिष्यते। प्रोफेसर कुमारः प्रोक्तवान् यत् प्रत्याशिनः केवलं अन्तर्जालमाध्यमेन एव आवेदनं कर्तुं शक्नुवन्ति। आवेदने किमपि काठिन्यम् अनुभूय प्रत्याशिनः 01140795000 अथ च 69227700 इत्यनयोः सम्पर्कसूत्रयोः सम्पर्कं विधातुं शक्नुवन्ति। सममेव cuet/ug@nta.ac.in इत्यस्मिन् ईमेल संकेते अपि सम्पर्कं विधातुं शक्नुवन्ति। तृतीया खेलो इंडिया विंटर गेम्स इति क्रीडास्पर्धा अद्यारभ्य जम्मू कश्मीरयोः बारामुला जनपदस्य गुलमर्गे समारब्धा। केन्द्रीय युव कार्य अथ खेलमन्त्री अनुराग सिंह ठाकुरः क्रीडानाम् उद्घाटनं कृतवान्। श्री अनुराग ठाकुर यः गुलमर्गस्य विश्व प्रसिद्धं स्की रिजॉर्ट इति स्थलं सम्प्राप्तवान्। 5 दिवसेभ्य प्रवर्तमानासु एतासु क्रीडासु देशस्य 15,000+ अधिकाः क्रीडकाः विभिन्नासु नवसंख्याक क्रीडासु भागं भजन्ति।